चन्द्रमावान् पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आपो अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायुरायतनं वेद आयतनवान् भवति आपो वै वायुरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मशतपत आयतनं वेद आयतनवान् भवति आपो वै अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योपास्नां प्रतिष्ठितां वेद प्रत्येवतिष्ठते राजाधिराजाय प्रसह्य सायिने नमो वयं वै श्रवणाय कुर्महे सर्वे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्य अनन्तरायाय सर्वस्तोमोतिराष्ट्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्रयुक्त्यै सर्वमेव तेनाप्नोति सर्वं जयति न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नागं निहितं गुहायां विभ्राजनेरत्यदयो विशन्ति वेदान्तविज्ञानसनिश्चितार्थाः संन्यासयोगाद्यदयः शुद्धसत्त्वाः ते ब्रह्मलोके दुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे
दह्रं विभावं परमेष्णभूतयत्पुण्डरीकं पुरमध्यसर्गस्थम् तत्रापि दह्रं गगनं विशाखस्तस्मिन् यदन्तस्तदुपासितव्यम् अस्मे रुद्रामेहनापर्वदासो रुद्रहत्ये भरहूतौ सजोषाः यशं सरेस्तु वदेदाहि भद्र इन्द्रज्येष्ठा अस्मान् भवन्तु देवाः कद्रुद्राय प्रदेदसे मेलुष्टमाय दब्दसे ओचे वसन्तं मृदे सर्वाह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः यो वेदारो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेण स यः परः स महेश्वरः नमः पार्वती ಕೆಲವೊಂದನ್ನ